गुरुभ्यो नमः। श्री दक्षिणामूर्ति अष्टकं व्यासकृतं। श्री व्यास उवाच। श्रीमद्गुरो निखिलवेदशिरो निगूढ ब्रह्मात्मबोधसुखसान्द्रतनो महात्मन् श्रीकान्तवाक्पतिमुखाखिलदेवसंघ स्वात्मावबोधकपरेश नमो नमस्ते। सान्निध्यमात्रमुपलभ्य समस्तमेतदाभाति यस्य जगदत्र चराचरं च चिन्मात्रतां निजकराङ्गुलिमुद्रया यः स्वस्यानिशं वदति नाथ नमो नमस्ते। जीवेश्वराद्यखिलमत्र विकारजातं जातं यतः स्थितमनन्तसुखे च यस्मिन् येनोपसंहृतमखण्डचिदेकशक्त्या स्वाभिन्नयैव जगदीश नमो नमस्ते। यः स्वांसजीवसुखदुःखफलोपभोग हेतोर्वपुंसि विविधानि च भौतिकानि निर्माय तत्र विशताकरणैः सहान्ते जीवेन साक्ष्यमत एव नमो नमस्ते। हृत्पुण्डरीकगतचिन्मणिमात्मरूपं यस्मिन् समर्पयति योगबलेन विद्वान् यः पूर्णबोधसुखलक्षण एकरूप आकाशवद्विभुरुमेश नमो नमस्ते। यन्मायया हरिहरद्रुहिणा बभूवुः सृष्ट्याधिकारिणी मे जगतामधीशाः यद्विद्ययैव परयात्र हि वस्य माया स्थैर्यं गता गुरुवरेश नमो नमस्ते। स्त्रीपुंनपुंसकसमाह्वयलिङ्गहीनोऽप्यास्ते त्रिलिङ्गक उमेश तयाय एव सत्यप्रबोधसुखरूपतया त्वरूपवत्वे न च त्रिजगदीश नमो नमस्ते। जीवत्रयं भ्रमति वै यदविद्ययैव संसारचक्र इह दुस्तरदुःखहेतौ यद्विद्ययैव निजबोधरतं स्ववस्य विद्यं च तद्भवति साम्ब नमो नमस्ते। इति श्रीव्यासकृत श्रीदक्षिणामूर्ति अष्टकं सम्पूर्णं शुभम्।